हरे ओम विक्रावन्नोदारिहं निष्णारस्वस्य वाजनः प्रभ्रामकाकरतत्प्रणायोगं चतार्षतो अभीष्टदा वीराञ्जने स्वामिने नमः दत्तास्नानं समर्पयामि विक्रावन्नोदारिहं निष्णारस्वस्य वाजनः प्रभ्रामकाकरतत्प्रणायोगं चतार्षतो वीराञ्जने स्वामी देवता परब्रह्मणे नमः दत्तास्तोपयामि स्नानानन्तरमध्ये परिमलपुष्पाणिं समर्पयामि एकार्तिमङ्गलादिभ्यनिराजनं सन्दर्शयामि तत्पुरुषाय विद्महे दशरथपुत्राय धीमहि तन्नास्त्रे कोदण्डरामचन्द्रस्वामी प्रचोदयात् वैष्णवीराञ्जने स्वामिने नमः एकार्तिमङ्गलादिभ्यनिराजनं सन्दर्शयामि देवतारक्षां धारयामि नमस्करोमि रङ्गत्रेण प्रहशुद्धोदकस्नानां च करिष्ये गंधे दैव गोदावरे सरस्वती नर्मदे सिन्धु कावेरी धरे सिन्धुं करो रङ्गत्रेण आज्य स्नानम् तेजोपि देवावद्विदात्मनात्वश्चित्रेण पवित्रेण ततो सूर्यस्य रश्मिभिः आज्येन स्नपयामि शुक्रमसे ज्योतिरसे तेजोसे देवावद्विदात्मनात्वश्चित्रेण पवित्रेण ततो सूर्यस्य रश्मिभिः आज्येन स्नपयामि आज्यस्नानानन्तरमध्ये मधुपर्कम् सन्तोषदे मदनक्षन्तोषदे मदमात्तार्तिमगुम्रदः मधुज्वारस्तु न पिता मधुमान्नो वनस्पतिर्मधुमा गुम्मस्तु सूर्यः माद्विर्गापो भवन्तु नः वीराञ्जने स्वामिने नमः मधुपर्कस्नानाञ्च करिष्ये मधुवाकारताय देवदक्षरन्ति सिन्धवः माद्वे सन्तोषदे मदनक्षन्तोषदे मधुमात्तार्तिमगुम्रदः मधुज्वारस्तु न पिता मधुमान्नो वनस्पतिर्मधुमा गुम्मस्तु सूर्यः माद्विर्गापो भवन्तु नः मधुना स्नापयामि मधुस्नानानन्तरमध्ये शर्करा वेदनाम्ने साधुर्मित्राय वरुणाय वायुवे बृहस्पते मधो मामदाभ्यः शर्करेण स्नापयामि फलोदकम् बृहस्पतिप्रचोदास्थानं दुग्धकुम्भसः अभीष्टदा वीराञ्जने स्वामिने नमः फलोदकस्नानाञ्च करिष्ये फलोदकस्नानानन्तरे परिमल पुष्पाणिं समर्पयामि योपां पुष्पं भेदान् पुष्पवान् प्रजावान् पुष्पवान् भवते चन्द्रमा वां पुष्पं पुष्पवान् प्रजावान् पुष्पवान् भवते य एवं भेद योपामायतनं वेद आयतनवान् भवते परिमलपुष्पाणिं समर्पयामि दिव्यश्रे परिमला धूपमाघ्रापयामि शाङ्गम् उग्रं द्वापं सुगन्धेन समानाहारं कपिलाग्रसंयुक्तं धूपोऽयां प्रतिगुह्यताम् वीराञ्जने स्वामी देवता परब्रह्मणे नमः दिव्यश्रे परिमला धूपमाघ्रापयामि ईशानां जगदोत्सवे गणपते विष्णाभरां प्रयसे तद्वक्षस्थलनित्यवासरदिकां दक्षान्ति संवर्धिनीं पद्मालङ्कृतवाणि पल्लवयुगां दद्भासनस्थां प्रियं वात्सल्यादिगुणोज्ज्वलां भगवतीं वन्दे जगन्मातरम् वीराञ्जने स्वामी देवता परब्रह्मणे नमः दिव्यश्रीपरिमलधूपमाघ्रापयामि एकार्तिमङ्गला दिव्यनीराजनं सन्दर्शयामि पुनाशं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं पादात्भजं वानरयोधमुख्यं श्रीरामदूतं शिरसा नमामि आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमान् प्रचोदयात् आञ्जनेय स्वामिने नमः आनन्द कर्पूरमङ्गलदिव्यनीराजनं सन्दर्शयामि देवतार्क्षां धारयामि नमस्करोमि आञ्जनेय स्वामी पादारविन्द गोविन्द कामिनः इतिपरोदकेन विस्तृज्य हरेः ओम् प्रहयुद्धालकस्थानाञ्च करिष्ये वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं समस्तपारे सर्वाणि रूपाणि विजित्य धीरः रामानि कृत्वा विवदन् यदास्ते धाता पुरस्ताच्छमुधा जहार
चक्रप्रभिद्वान् प्रतिशतस्रः तमेवं विद्वानमृत इह भवते नान्यन्तारयणाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासम् देहनाकम् हरिमानस्तजन्ते यद्धपूर्वे साध्यासन्ति देवाः अभीष्टदा विराञ्जने स्वामिने नमः तदङ्गत्रेण गन्धस्नानम् हिरण्यस्नानाम् च करिष्ये भोजो देवेभ्यो जातः नमो ऋताय ब्राह्मये ऋतम् ब्राह्मम् जनेन्तः लोकधारिणी उद्धृताधराहेन कृष्णेन शतबाहुना परिमल पुष्पाणिं समर्पयामि राजाय प्रदयसाहिने नमोऽयं वै श्रवणाय कुर्महे मे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः दिव्यश्री परिमल धूममाघ्रापयामि एकार्त्यमङ्गलदिव्यनीराजनं सन्दर्शयामि धूमदीपानन्तरमध्ये नारीकेलगन्धद्वयं निवेदयामि कर्पूरमङ्गल दिव्यनीराजनं सन्दर्शयामि ॐ श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनामतत्तुल्यं राम नाम प्राणने रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सिद्धाय पते नमः अभीष्टश्रीराञ्जनेय स्वामी देवता परब्रह्मणे नमः आनन्द कर्पूरमङ्गलदिव्यनीराजनं रामयोगवः सानवर्धेन सातां हेरणाय तत्त्वदयो भैष्मतुमुहूर्तः तस्य वागेदेनः सुदेव मातरः तस्मादङ्गमावगो सक्षयाय जन्मदान् आभोषणयता जनः नर्वगस्माङ्गपनुष्टवेदो वैष्णवस्विराञ्जने स्वामी देवता परब्रह्मणे नमो नमः उपरि हरिद्रा कुङ्कुम सिन्धूराणि समर्पयामि श्रीगन्धनं समर्पयामि तदङ्गत्रेण उपरि हिरण्यस्नानान् च करिष्ये हरिः ॐ तत्पुरुषाय विद्महे दशरथपुत्राय धीमहि तन्नोऽस्त्रे उदन्धरामचन्द्रस्वामी प्रचोदयात् महादेवी च विद्महे रामः प्रियाय धीमहि भाय नमः ओं महादेश्याय नमः ओं सुदुर्भावे नमः ओं धीनबन्धवे नमः ओं महात्मने नमः ओं भद्रवत्सलाय नमः ओं अंजनघात्रे नमः ओं श्रीये नमः ओं वाग्मिने नमः ओं कामलेन प्रथमनाय नमः ओं हरिमर्कटमर्कटाय नमः ओं शान्ताय नमः ओं शान्ताय नमः ओं प्रसन्नात्मने नमः ओं योगिने नमः ओं रामकथालोलाय नमः ओं सीतान्वेषणपण्डिताय नमः ओं वज्रनकाय नमः ओं लक्ष्मी नमः ओं मित्रपुष्टाय नमः हर्ते नमः ओं आदित्ये नमः ओं ज्योत्ये नमः ओं ज्योत्ताय नमः ओं सुधाय नमः ओं सुधारिण्ये नमः ओं कमलाय नमः ओं कान्ताय नमः ओं क्षमाय नमः ओं क्षीरसुन्दराय नमः ओं गोदम्भवाय नमः ओं अनुग्रहप्रदाय नमः ओं बुद्धये नमः ओं वरदाय नमः ओं हरिवल्लभाय नमः ओं अशोकाय नमः अमृताय नमः तीर्थाय नमः लोकलोकविनाशिन्ये नमः धर्मनिलयाय नमः करुणाय नमः लोकमात्रे नमः ओं बद्धप्रियाय नमः पद्मास्ताय नमः पद्माक्षे नमः ओं बद्धसुन्दर्ये नमः पद्मातभाय नमः पद्ममुखे नमः पद्मनाभप्रियाय नमः रामाय नमः पद्ममालाधराय नमः देव्यै नमः पद्मिन्यै नमः पद्मगन्धिन्यै नमः पद्मात्रिकाय नमः सर्वकालज्ञानसम्पन्नाय नमः भुवनेश्वरते नमः सीता महालक्ष्मी देवता प्रीत्यर्थम् अष्टोत्तरशतदिव्यनामावलिपूज्यां करिष्ये ब्रह्माण्डनायकस्य अमीश्वरविराञ्जनेय स्वामी देवता परब्रह्मणे नमः ऋग्वेदप्रियां ऋग्वेदमुदारजान् अग्निमेले पुरोहित सर्वमायनेते विष्णुदेव प्राजापत्यं राजस्वासं गोपत्यं सुतोमृतत्वमश्यते सुतोमृतत्वमश्यते च एवं वेद इत्युपनिषतो हरिः ओं स्वस्ते स्वामिनः भगवद्गीतमुदारयाम्
ఓం పవిత్రాణాయ సాధూనాం ధనాసాధునాం ధర్మసంస్థాపనార్థాయ బ్రహ్మవామికే యుగే హరి ఓం శ్రీ వెంకటేశ యదుకులభూషణ యశోదనందన రాధాపతే గోపాల కృష్ణ యదుకులభూషణ యశోదనందన రాధాపతే గోపాల కృష్ణ ఆదిశేష అనంత శయన శ్రీనివాస శ్రీ వెంకటేశ సాగరలంకన శ్రీరామదూత అంజని పుత్ర శ్రీ ఆంజనేయ సాగరలంకన శ్రీరామదూత అంజని పుత్ర శ్రీ ఆంజనేయ ఆదిశేష అనంత శయన శ్రీనివాస శ్రీ వెంకటేశ కలియుగ దేవా కరుణించరావా మంగాపతే శ్రీ వెంకటేశ కలియుగ దేవా కరుణించరావా మంగాపతే శ్రీ వెంకటేశ ఆదిశేష అనంత శయన శ్రీనివాస శ్రీ వెంకటేశ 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 పాహి మాం శ్రీనివాస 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 రక్షమం వెంకటేశ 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 పాహి మాం శ్రీనివాస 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 రక్షమం వెంకటేశ పాహి మాం శ్రీనివాస రక్షమం శ్రీనివాస రక్షమాం వెంకటేశ పాహి మాం హరే ఓం స్వస్తి అభీష్ట శ్రీ వీరాంజనేయ స్వామి దేవతా పరబ్రహ్మణే నమః స్వామినః నానావిధ దివ్య ప్రమదం దప్పహామి సింహం జప్పరిషురైర్పార్ ఏరుగండమహాల్వరైత్తోల్ సింహాల్ సింహం జరవరాల్ వెట్టేలోల్ వరంభావాల్ స్వామినః సాత్వమరయ సమర్పయామి నిత్యారాధనా సంకల్పిత నిర్విఘ్నేన పరిసమాప్త్య మాకేం వద్దులే పర్వాలేదు పదం ఇంకా పూజ రంగ కళగడైన మాధవ స్వామి పూజ చేసిన కష్టములొచ్చిన స్వామి